ॐ ऐं ह्रीं श्रीं श्रीश्यामला श्रीश्यामलादेव्यै नमः ॐ मथ श्रीश्यामलादण्डकम् ध्यानम् ॐ माणिक्यवीणामुपलालयन्ती मदालसां मञ्जुलवाग्विलासां माहेन्द्रनीलद्युतिकोमलाङ्गीं मातङ्गकन्यां मनसा स्मरामि चतुर्भुजे चन्द्रकलावतंसे कुचोन्नते कुङ्कुमरागशोणे पुष्पबाणहस्ते नमस्ते जगदेकमातः मातामरकथश्यामा मातङ्गी मदशालिनी कुर्यात्कटाक्षं कल्याणी कदम्बवनवासिनी जय मातङ्गतनये जय नीलोत्पलद्युते जय सङ्गीतरसिके जय लीलाशुकप्रिये जय जननि सुधा संरूढबिल्वाटवि मध्यकल्पद्रुमाकल्प कादम्बकान्तारवासप्रिये कृत्तिवासप्रिये सर्वलोकप्रिये सादरारब्धसङ्गीतसम्भावना सम्भ्रमालोलनीपस्रगा बद्ध चूलीसनाथत्रिके सानुमत्पुत्रिके शेखनीभूतशीतांशुरेखा मयूखावलीबद्ध सुस्निग्धनीलालकश्रेणि शृङ्गारिते लोकसम्भाविते कामलीला धनुस्तन्निभ्रूलता पुष्पसन्दोघ सन्देह कृल्लोचने वाक्सुधासे चने, वाक चने। चारुगोरोचन पङ्केलीललामाभिरामे सुरामे रमे प्रोल्लसद्वालिका मुक्तिकश्रेणिका न्द्रिकामण्डलोद्भासि लावण्यगण्डस्थलन्यस्त कस्तूरिकापत्र रेखा समुद्भूत सौरभ्य सम्भ्रान्त भृङ्गाङ्गनागीत सान्द्रे भवन्मन्द्रतन्त्रेश्वरे सुस्वरे भास्वरे वल्लकीवादनप्रक्रिया लोलतालीदला बद्ध ताटङ्कभूषाविशेषान्विते सिद्धसम्मानिते दिव्यहालामदोद्वेलहेलालस चक्षुरान्दोलन श्रीसमाक्षिप्तकर्णैकनीलोत्पले श्यामले पूरिताशेषलोकाभिवाञ्छाफले श्रीफले स्वेद बिंदु लसत्फाल लावण्य निश्यंद संदोग संदेग कृन्नासिका मोक्तिके सर्व विश्वात्मिके सर्व कालिके मुग्धमन्दस्मितोदारवक्त्रस्फुरत् स्फुरत् पूगताम्बूलकर्पूर खण्डोत्करे ज्ञानमुद्राकरे सर्वसम्पत्करे पद्मभास्वत्करे श्रीकरे कुन्दपुष्पद्युतिस्निग्धदन्तावलि निर्मलालोल कल्लोल सम्मेलनस्मेरशोणाधरे चारुवीणाधरे पक्वबिम्बाधरे सुललितनवयौवनारम्भचन्द्रोदयोद्वेलावण्यदुग्धारणवाविर्भवत् कम्बुबिम्बोकभृत्कन्थरे सत्कलामन्दिरे मन्थरे दिव्यरत्नप्रभाबन्धुरच्छन्न हारादिभूषासमुद्योत मानानवद्याङ्ग शोभे शुभे रत्नकेयोररश्मिच्छटा पल्लव राजिते योगिभिः पूजिते विश्वदिङ्मण्डलव्याप्तमाणिक्यतेजस्फुरत् कङ्कणालङ्कृते विभ्रमालङ्कृते साधुभिपूजिते वासरारम्भवेलासमुज्जृम्बमाणारविन्दप्रतिद्वन्द्विपाणिद्वये सन्ततोऽद्यद्वये अद्वये दिव्यरत्नोर्मिकादिधिति स्तोम सन्ध्यायमानाङ्गुली पल्लवोद्यन्नखेन्दुप्रभामण्डले सन्नुताखण्डले चित्प्रभामण्डले प्रोलसत्कुण्डले तारकाराजिनीकाशघारावलि स्मेर् चारुस्तना भोग भारानमन्मध्यवल्ली बलिच्छेद वीची समुद्यत्समुल्लास सन्दर्शिताकार सौन्दर्यरत्नाकरे वल्लके भृत्करे किङ्कर श्रीकरे हेमकुम्भोपमोत्तुङ्गभक्षोज भारावनम्रे त्रिलोकावनम्रे लसद्वृत्तगम्भीरनाभीसर स्थिरशैवालशङ्काकर श्यामरो मावलीभूषणे मञ्जुसम्भाषणे चारुषिञ्चत्कटिसूत्रनिर्भत्सितानङ्गलीला धनुषिञ्चिनीडम्बरे दिव्यरत्नाम्बरे पद्मरागोलसन्मेखला शोभाजितस्वर्णभूभृत्तले चन्द्रिका शीतले विकसितनव किंशु काताम्र दिव्यांशु चारूरुशोभा पराभूत सिन्दूरशोणाय मानेन्द्र मातङ्गहस्तार्गले वैभवानर्गले श्यामले कोमलस्निग्धनीलोत्पलोत्पादितानङ्ग तूणीरशङ्काकरोदार जङ्घालते चारुलीलागते नम्रदिक्पालसीमन्ति निकुन्तलस्निग्धनीलप्रभापुञ्च सञ्जातदुर्वाङ्कुराशङ्क सारङ्गसंयोगरिङ्खन्नखेन्दुज्वले प्रोज्वले निर्मले प्रह्वदेवेश लक्ष्मीश भूतेश तोयेश कीनाश दैत्येश यक्षेश लक्ष्मी संमृष्टबालातपोद्दामलाक्षारसारुण्यतारुण्यलक्ष्मीगृहीताङ्घ्रिपद्मे सुपद्मे भूमे सुरुचिरनवरत्नपीठस्थिते सुस्थिते रत्नपद्मासने रत्नसिंहासने शङ्खपद्मद्वयोपाश्रिते विश्रुते तत्र विघ्नेशदुर्गावटुक्षेत्रपालैर्युते मत्तमातङ्गकन्या समूहान्विते भैरवैरष्टभिर्वेष्टिते मञ्चुला मेन काद्यङ्गनामानिते देवि वामादिभिः शक्तिभिः सेविते धातृलक्ष्म्यादिशक्त्यष्टकै संयुते मातृकामण्डलैर्मण्डिते यक्षगन्धर्वसिद्धाङ्गनामण्डलैरर्चिते भैरवी संवृते पंचबाणात्मिके पंचबाणे न संभाते प्रीतिभाजा वसान भक्तिभाज परम श्रेयसे कल्पसे योगिना मानसे द्योतसे छंद मोजसा भ्राजसे गीत विद्या विनोदाति तृष्णन कृष्णेन संपूज्यसे भक्तिमचेत वेदसा स्तूस विश्वरुद्येन वाद्येन विद्याधरसे श्रवणहरणदक्षिणक्वाणया वीणय किन्नरैर्गीयसे यक्षगन्धर्वसिद्धाङ्गन मण्डलैरर्च्यसे सर्वसौभाग्यवाञ्चावतीभिर्वधूभिस्सुराणां समाराध्यसे सर्वविद्याविशेषात्मकं चाटुगाथासमुच्चारणं कण्ठमूलोलसद् वर्णराजित्रयं कोमलश्यामलोदार पक्षद्वयं तुंडशोभाति किं शुकं तं शुकं लालयन्ती परिक्रीडसे पाणिपद्मद्वयेन क्षमालामपि ज्ञानसारात्मकं पुस्तकं चापरेणङ्कुशं पाशमाबिभ्रति तेन सञ्चिन्त्यसे चेतसा तस्य वक्त्रान्तरा गद्यपद्यात्मिका भारतीनिःसरेत् येन वा यावका तस्य वश्या भवन्ति स्त्रियः पुरुषा येन वा शातकं वद्युतिर्भाव्यसे सोऽपि लक्ष्मीसहस्रैः परिक्रीडते किन्न सिद्धेद्वपुष्यामलं कोमलं चन्द्रचूडान्वितं तावकं ध्यायत तस्य लीलासरोवारिधि तस्य केलीवनं नन्दनं तस्य भद्रासनं भूतलम् तस्य गिरदेवता किं करी तस्य चाज्ञा करी श्री स्वयं सर्वतीर्थात्मिके तीर्थात्मिके सर्व मन्त्रात्मिके सर्व यन्त्रात्मिके सर्व तन्त्रात्मिके सर्व चक्रात्मिके सर्व शक्त्यात्मिके सर्व पीठात्मिके सर्व वेदात्मिके सर्व विद्यात्मिके सर्वयोगात्मिके सर्ववर्णात्मिके सर्वगीतात्मिके सर्वनादात्मिके सर्वशब्दात्मिके सर्वविश्वात्मिके सर्ववर्गात्मिके सर्वतत्वात्मिके सर्वमुद्रात्मिके शब्दात्मिके सर्वसर्वात्मिके सर्वगे सर्वरूपे हे जगन्मातृके पाहि मां पाहि मां पाहि मां देवि तुभ्यं नमो देवि तुभ्यं नमो देवि तुभ्यं नमो देवि तुभ्यं नमः हरिः विरचितं इति श्री श्यामला श्रीश्यामलादण्डकम् सम्पूर्णम् हरिः ओं तत्सत् श्रीश्यामला माता अर्पणमस्तु श्रीशारदा रामकृष्णार्पणमस्तु